अथ चतुर्विंशोऽध्यायः। श्रीशुक उवाच अधस्तात् सवितुर्योजनायुतेश्वर्भानुर्नक्षत्रवच्चरतीत्येके योऽसावमरत्वं ग्रहत्वं चालभत भगवदनुकम्पया स्वयमसुरापसदः संहिकेयो ह्यतदर्हस्तस्य तात जन्मकर्माणि च उपरिष्टाद् वक्ष्यामः। यददस्तरणेर्मण्डलं प्रतपतस्तद्विस्तरतो योजनायुतमाचक्षते 12,000 सोमस्य 13,000 राहोर्यः पर्वणि तद्व्यवधानकृद्वैरानुबन्धः सूर्यचन्द्रमसावभिधावति। तन्निशम्यो भयत्रापि भगवता रक्षणाय प्रयुक्तं सुदर्शनं नाम भागवतं दयितमस्त्रं तत्तेजसा दुर्विषहं मुहुः परिवर्तमानमभ्यवस्थितो मुहूर्तम् उद्विजमानश्चकितहृदय आरादेव निवर्तते तदुपरागमिति वदन्ति लोकाः। ततोऽधस्तात् सिद्धचारणविद्याधराणां सदनानि तावन्मात्र एव। ततो अधस्ताद् यक्षरक्षः पिशाच प्रेतभूतगणानां विहाराजिरमन्तरिक्षं यावद् वायुः प्रवाति यावन्मेघा उपलभ्यन्ते। ततो अधस्तात् शतयोजनान्तर इयं पृथिवी यावद्धंसभासश्येन सुपर्णादयः पतत्रिप्रवरा उत्पतन्तीति। उपवर्णितं भूमेर्यथा सन्निवेशावस्थानमवनेरप्यधस्तात् सप्तभूविवरा एकैकशो योजनायुतान्तरेणायाम विस्तारेणोपक्लृप्ता अतलं वितलं सुतलं तलातलं महातलं रसातलं पातालमिति। एतेषु हि बिलस्वर्गेषु स्वर्गादपि अधिककामभोगैश्वर्यानन्दभूतिविभूतिभिः सुसमृद्धभवनोद्यानाक्रीडविहारेषु दैत्यदानवकाद्रवेया नित्यप्रमुदितानुरक्तकलत्रापत्यबन्धुसुहृदनुचरा गृहपतय ईश्वरादप्यप्रतिहतकामा मायाविनोदा निवसन्ति। येषु महाराज मयेन मायाविना विनिर्मिताः पुरो नानामणिप्रवरप्रवेकविरचितविचित्रभवनप्राकार गोपुरसभा चैत्यचत्वरायतनादिभिर्नागासुरमिथुनपारावत शुकसारिकाकीर्णकृत्रिमभूमिभिर्विवरेश्वरगृहोत्तमैः समलङ्कृताश्चकासति। उद्यानानि चातितरां मन इन्द्रियानन्दिभिः कुसुमफलस्तबकसुभगकिसलयावनतरुचिरविटपविटपीनां लताङ्गालिङ्गितानां श्रीभिः समिथुनविविधविहङ्गमजलाशयानाम् अमलजलपूर्णानां जशकुलोल्लङ्घनक्षुभितनीरनीरजकुमुदकुवलयकह्लारनीलोत्पललोहितशतपत्रादिवनेषु कृतनिकेतनानाम् एकविहाराकुलमधुरविविधस्वनादिभिरिन्द्रियोत्सवैरमरलोकश्रियमतिशयितानि यत्र हवाव न भयम् अहोरात्रादिभिः कालविभागैरुपलक्ष्यते। यत्र हि महाहि प्रवरशिरोमणयः सर्वं तमः प्रबाधन्ते। न वा एतेषु वसतां दिव्यौषधिरसरसायनान्नपानस्नानादिभिराधयो व्याधयो वलीपलितजरादयश्च देहवैवर्ण्यदौर्गन्ध्यस्वेदक्लमग्लानिरिति वयो अवस्थाश्च भवन्ति। न हि तेषां कल्याणानां प्रभवति कुतश्चन मृत्युर्विना भगवत्तेजसश्चक्रापदेशात्। यस्मिन् प्रविष्टे असुरवधूनां प्रायः पुंसवनानि भयादेव स्रवन्ति पतन्ति च। अथातले मयपुत्रो असुरो बलो निवसति येन हवा इह सृष्टाः शर्णवतिर्मायाः काश्चनाद्यापि मायाविनो धारयन्ति। यस्य च जृम्भमाणस्य मुखतस्त्रयः स्त्रीगणा उदपद्यन्त स्वैरिण्यः कामिन्यः पुंश्चल्य इति। या वै बिलायनं प्रविष्टं पुरुषं रसेन हाटकाख्येन साधयित्वा स्वविलासावलोकनानुरागस्मितसंलापोपगूहनादिभिः स्वैरं किल रमयन्ति। यस्मिन्नुपयुक्ते पुरुष ईश्वरोऽहं सिद्धोऽहम् इति अयुतमहागजबलमात्मानमभिमन्यमानः कथ्यते मदान्ध इव। ततो अधस्ताद् वितले हरो भगवान् हाटकेश्वरः स्वपार्षदभूतगणावृतः प्रजापतिसर्गोपबृंहणाय भवो भवान्या सह मिथुनीभूत आस्ते। यतः प्रवृत्ता सरित्प्रवरा हाटकी नाम भवयोर्वीर्येण यत्र चित्रभानुर्मातरिश्वना समिध्यमान ओजसा पिबति तन्निष्ठ्यूतं हाटकाख्यं सुवर्णं भूषणेनासुरेन्द्रावरोधेषु पुरुषाः सह पुरुषिभिर्धारयन्ति। ततो अधस्तात् सुतले उदारश्रवाः पुण्यश्लोको विरोचनात्मजो बलिर्भगवता महेन्द्रस्य प्रियं चिकीर्षमाणेन अदितेर्लब्धकायो भूत्वा वटुवामनरूपेण पराक्षिप्तलोकत्रयो भगवदनुकम्पयैव पुनः प्रवेशित इन्द्रादिष्वविद्यमानया सुसमृद्धया श्रियाभिजुष्टः स्वधर्मेणाराधयंस्तमेव भगवन्तमाराधनीयमपगतसाध्वस आस्ते अधुनापि। नो एवैतत् साक्षात्कारो भूमिदानस्य
यत्तद् भगवत्यशेष जीवनिकायानां जीवभूतात्मभूते परमात्मनि वासुदेवे तीर्थतमे पात्र उपपन्ने परया श्रद्धया परमादर समाहित मनसा संप्रतिपादितस्य साक्षादपवर्गद्वारस्य यद्बिलनिलयैश्वर्यम् यस्य हवावक्षुत्पतन प्रस्खलनादिषु विवशः सकृन्नामाभिगृणन् पुरुषः कर्मबन्धन मंजसा विधुनोति यस्य हैव प्रतिबाधनं मुमुक्षवो अन्यथैवोपलभन्ते तद्भक्तानाम् आत्मवतां सर्वेषाम् आत्मन्यात्मद आत्मतयैव न वै भगवान् नूनममुष्यानुजग्राह यदुत पुनरात्मानुस्मृतिमोषणं मायामय भोगैश्वर्यमेवातनुतेति यत्तद्भगवता अनधिगतान्योपायेन याच्याच्छलेनापहृत स्वशरीरावशेषित लोकत्रयो वरुणपाशैश्च सम्प्रतिमुक्तो गिरिदर्यां चापविद्ध इति होवाच। नूनं बतायं भगवान् अर्थेषु न निष्णातो योऽसाविन्द्रो यस्य सचिवो मंत्राय वृत एकान्ततो बृहस्पतिस्तमतिहाय स्वयं उपेन्द्रेणात्मानमयाचतात्मनश्चाशिषो नो एव तद्दास्यम् अतिगम्भीरवयसः कालस्य मन्वन्तरपरिवृत्तं कियल्लोकत्रयमिदम् यस्यानुदास्यमेवास्मत्पितामहः किल वव्रे न तु स्वपित्र्यं यदुताकुतो भयं पदं दीयमानं भगवतः परमिति भगवतो परते खलु स्वपितरि तस्य महानुभावस्यानुपथममृजितकषायः को वास्मद्विदः परिहीण भगवदनुग्रह उपजिगमिष्यतीति तस्यानुचरितमुपरिष्टाद् विस्तरिष्यते यस्य भगवान् स्वयं अखिल जगद्गुरुर्नारायणो द्वारि गदापाणिरवतिष्ठते निजजनानुकम्पितहृदयो येन अंगुष्ठेन पदा दशकन्धरो योजनायुतायुतं दिग्विजय उच्चाटितः ततो अधस्तात् तलातले मयो नाम दानवेन्द्रस्त्रिपुराधिपतिर्भगवता पुरारिणा त्रिलोकीशं चिकीर्षुणा निर्दग्ध स्वपुरत्रयस्तत्प्रसादाल्लब्धपदो मायाविनाम् आचार्यो महादेवेन परिरक्षितो विगत सुदर्शन भयो महीयते ततोऽधस्तान् महातले काद्रवेयाणां सर्पाणां नैकशिरसां क्रोधवशो नाम गणः कुहकतक्षककालीय सुषेणादिप्रधाना महाभोगवन्तः पतत्रिराजाधिपतेः पुरुषवाहादनवरतमुद्विजमानाः स्वकलत्रापत्य सुहृत्कुटुम्बसङ्गेन क्वचित् प्रमत्ता विहरन्ति ततोऽधस्ताद् रसातले दैतेया दानवाः पणयो नाम निवातकवचाः कालेया हिरण्यपुरवासिन इति विबुधप्रत्यनीका उत्पत्त्या महौजसो महासाहसिनो भगवतः सकललोकानुभावस्य हरेरेव तेजसा प्रतिहतबलावलेपा बिलेशया इव वसन्ति ये वै सरमया इन्द्रदूत्या वाग्भिर्मन्त्रवर्णाभिरिन्द्राद् बिभ्यति ततोऽधस्तात् पाताले नागलोकपतयो वासुकी प्रमुखाः शंख कुलिक महाशंख श्वेत धनंजय धृतराष्ट्र शंखचूड कंबलाश्वतर देवदत्तादयो महाभोगिनो महामर्षा निवसन्ति येषामो हवै 5-7-10-100 फणासु विरचिता महामणयो रोचिष्णवः पाताल विवरतिमिरनिकरं स्वरोचिषा विधमन्ति इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पंचमस्कन्धे राह्वादि स्थिति बिलस्वर्ग मर्यादा निरूपणं नाम 24 अध्यायः।